मैत्री संस्कृता संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् देशस्य विकासाय अधिकाधिकाः महिलाः राजनीतौ आगच्छेयुः। श्रीमोदी ह्यः बांकुरा जनपदस्य विष्णुपुर नगरे आयोजिते जनसभायाम् आरोपितवान् यत् तृणमूल कांग्रेस दलं 39-20सहस्रतमे वर्षे महिला आरक्षण विधेयकस्य पालनं निरोद्धुं कांग्रेस दलेन सह संयुता आसीत्। सः सबलं प्रतिपादितवान् यत् भारतीय जनता पार्टी इति दलम् इदानीं महिला सशक्तीकरणस्य पर्यायः अभवत्, अपि च तेषां सुरक्षायै प्रतिबद्धः अस्ति। प्रधानमंत्री आरोपितवान् यत् तृणमूल कांग्रेस दलं तथा कांग्रेस दलम् उभे आदिवासी जनानां विरोधिनौ स्तः। तेन उक्तं यत् राष्ट्रपतेः चयन समये उभाभ्यां दलाभ्यां द्रौपदी मुर्मुः विरुद्धं प्रत्याशी स्थापितः आसीत्। श्रीमोदी आरोपितवान् यत् तृणमूल कांग्रेस दलस्य शासनकाले पश्चिमबंग राज्यस्य जनानां मध्ये भयस्य वातावरणं निर्मितम् आसीत्। तेन उक्तं यत् जनाः अधुना भारतीय जनता पार्टी इति दलं प्रति विश्वासं प्रदर्शयन्ति। पश्चिमबंगे तृणमूल कांग्रेस दलस्य अध्यक्ष तथा पश्चिमबंगस्य मुख्यमंत्री ममता बनर्जी हुगली पूर्व वर्धमान जनपदयोः दलस्य प्रत्याशिनां समर्थनार्थं जनसभाः कृतवती। तमिलनाडु राज्ये भारतीय जनता पार्टी इति दलस्य वरिष्ठ नेता तथा केंद्रीय गृह मंत्री अमित शाह ईरोड जनपदस्य शिवगिरी मोडक्कुरिची स्थानयोः निर्वाचन प्रचारः कृतवान्। सः अवदत् यत् राज्ये एआईएडीएमके दलस्य महासचिवः एडप्पडी के पलानीस्वामी नेतृत्वे एनडीए संघटनं सुदृढं सफलं च अस्ति। सः डीएमके प्रशासनस्य निष्क्रियतां जनकल्याणस्य उपेक्षां च आलोचितवान्। भारतस्य उपराष्ट्रपति सीपी राधाकृष्णन् द्विदिवसीयायाः आधिकारिकयात्रायाः कृते कोलंबो नगरे सम्प्राप्तवान्। ह्यः कोलंबो स्थिते राष्ट्रपति सचिवालये अनुराग कुमार दिसानायके इत्यनेन सह मेलनं कृतवान्। उभौ नेतारौ भारत श्रीलंका देशयोः मध्ये इतिहासस्य तथा सांस्कृतिक सम्बन्धानां दृढ आधारे स्थापितानां सम्बन्धानाम् अधिक सुदृढीकरणार्थं विस्तृतां सार्थकां च चर्चाम् अकुरुताम्। उपवेशनेऽस्मिन् श्री राधाकृष्णन् भारतस्य पडोसी प्रथमम् इति नीतौ प्रतिबद्धतां प्रकटयता पारस्परिक विकासार्थं निरन्तर सहयोगस्य आवश्यकतां प्रतिपादितवान्। एषा यात्रा उभयोः देशयोः मध्ये द्विपक्षीयानां सम्बन्धानां निरन्तर प्रगतिं प्रदर्शयति। सर्वोच्च न्यायालयः देशे सर्वत्र मार्ग सुरक्षां संवर्धयितुं निर्देशां प्रख्यापितवान्। न्यायालयः उक्तवान् यत् प्रशासनिक दोषः अथवा आधार सम्भूत रचनायाः अभावेन च सुदीर्घ मार्गाः संकट मार्गाः न भवेयुः इति। ऋतुविज्ञान विभागेन पूर्वीय राजस्थान, पूर्वीय उत्तर प्रदेश, झारखंड, ओडिशा चेत्यादिषु राज्येषु उष्णलहर्याः संभावना प्रकटिता। अनेन विभागेन आगामिनोः द्वयोः दिवसयोः तटीय आंध्रप्रदेशे, तटीय कर्णाटके, तमिलनाडु, पुदुचेरी, कराईकल चेत्यादिषु क्षेत्रेषु उष्ण आर्द्रयुक्तस्य संभावना अपि सूचिता अस्ति। अरुणाचल प्रदेशे, असमे तथा मेघालये एप्रिल मासस्य 22 दिनाङ्कपर्यन्तं तीव्रवृष्टेः संभावना अस्ति। उत्तरीय आन्तरिक कर्णाटके आगामिनयोः द्वयोः दिवसयोः गर्जन विद्युत् सहित हिमपातः अपि संभाव्यते। समग्रे देशे अक्षय तृतीया पर्व उत्साहेन आचर्यते। एषः पर्व सौभाग्यस्य सफलतायाश्च प्रतीकः अस्ति। अस्मिन् दिने जनाः देवताभ्यः सौभाग्यप्राप्तये प्रार्थनां कुर्वन्ति। प्रधानमन्त्री नरेन्द्र मोदी अक्षय तृतीयायाः अवसरे नागरिकेभ्यः शुभाशंसाः प्रेषितवान्। सामाजिक माध्यमेषु एकस्मिन् लेखे प्रधानमन्त्रिणा उक्तं यत् अयम् उत्सवः पुण्यकर्मणां दानस्य सेवायाश्च मार्गे चलितुं प्रेरयति।
समग्रे देशे ह्यः परशुराम जयन्ती अपि आचर्यते। भगवान् परशुरामः श्रीविष्णोः षष्ठः अवतारः अस्ति। अस्मिन् अवसरे प्रधानमन्त्रिणा शुभकामनाः कृता यत् अद्वितीय पराक्रमस्य ज्ञानस्य च प्रतीकस्य भगवतः परशुरामस्य कृपा प्रत्येकस्य हृदये नूतनाम् ऊर्जाम् आत्मविश्वासं च पूरयतु। सः अवदत् यत् भगवतः परशुरामस्य आशीर्वादः प्रत्येकं जीवनं सुखेन शान्त्या समृद्ध्या च आलोकयतु। अशेषे अद्य समग्र देशे विश्वगुरुः सांस्कृतिकनायकः बसवेश्वर जयन्ती उत्सवः भक्तिभावनया आचर्यते। अस्मिन् अवसरे ज्येष्ठनेतारः सर्वेभ्यः देशवासिभ्यः शुभकामनाः प्रवोचन् इति वार्ताः। धन्यवादाः। श्री गुरुभ्यो नमः।